नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। नमो नवघन श्याम काम कामित देहिने कमला काम सौदाम कणकामुक गेहिने अद्य प्रथम मिथ्यात्व लक्षणस्य ब्रह्मानन्दीय व्याख्याने विद्यमानाः केचन विशेषाः निरूप्यन्ते। सदसद्विलक्षणत्वं मिथ्यात्वम् इति प्रथमं मिथ्यात्वलक्षणं निरूपितम्। तत्र किमिदं मिथ्यात्वं साध्यते इति सिद्धिवाक्यं वर्तते। किमिदं मिथ्यात्वं साध्यते, तत्र किमिदं मिथ्यात्वं साध्यते इत्यत्र किञ्चित् व्याख्यानं कृतं। मिथ्यात्वम् इत्यस्य मिथ्यात्वं मिथ्याशब्दार्थः इति व्याख्यानं कृतं। किमिदं मिथ्यात्वं साध्यते इत्यत्र मिथ्यात्वम् इति प्रतीकं गृहीत्वा मिथ्याशब्दार्थः इति ब्रह्मानन्दीयव्याख्यानं। किमर्थं वदामि इत्युक्ते किञ्चित् सूक्ष्मम् आलोच्य सर्वत्र पदार्थव्याख्यानं कुर्वन्ति। अत्र मिथ्यात्वम् इत्यस्य मिथ्याशब्दार्थः इति किमर्थम् अर्थवर्णनं कृतम् इत्युक्ते नो चेत् किं स्यात्, मिथ्यात्वम् इत्युक्ते पञ्चविधानि मिथ्यात्वस्वरूपाणि अत्र निरुक्तानि वर्तन्ते। तेषु अन्यतमं मिथ्यात्वम् इति आयाति। एवं यदि अर्थः स्वीक्रियते तर्हि विलक्षणत्वाद्यन्यतमं खलु मिथ्यात्वं। सदसद्विलक्षणत्व प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्व आदि पञ्च अन्यतमम् इदमेव मिथ्यात्वं। यदि एवम् अर्थं स्वीकृत्य पङ्क्तिः योज्यते तर्हि कीदृशः वाक्यार्थः स्यात्? किमिदं मिथ्यात्वं साध्यते इत्युक्ते किमिदं सदसद्विलक्षणत्वाद्यन्यतमं साध्यते इति स्यात्। अयं च अनुपपन्नः वाक्यार्थबोधः। किमिदं सदसद्विलक्षणत्वाद्यन्यतमं साध्यते एवं वाक्यार्थः स्यात्, स च वाक्यार्थः अनुपपन्नः इति कृत्वा किमिदं मिथ्यात्वं साध्यते इत्यस्मिन् सिद्धिग्रन्थे सिद्धिवाक्ये मिथ्यात्वम् इत्यस्य मिथ्याशब्दार्थः किमिदं मिथ्याशब्दार्थः साध्यते। मिथ्याशब्दस्य अर्थः कः साध्यते? मिथ्याशब्दस्य अर्थः खलु साध्यते भवतः पक्षे, सः कः इति प्रश्नवाक्यस्य योजनं कर्तव्यम्। अनन्तरमपि अग्रे अपि लिखितं मिथ्याशब्दार्थतावच्छेदकम् इत्यादि किञ्चित् तत्र निरूपणमस्ति। तद्विषये अग्रे अधिकं न वक्तुमिच्छामि। अनन्तरं अत्र महान् विशेषः कोऽपि नास्ति। सामान्यतः अस्माभिः मूलव्याख्यानकाले यः अर्थः निरूप्यते स एव प्रायेण
बहुत्र निरूपितः। किञ्चित् किञ्चित् विशेषाः न सन्ति इति न, परन्तु इदं तु मया इदमपि आरम्भे विद्यते इति कृत्वा उक्तं तावदेव। सत्प्रतियोगिक असत्प्रतियोगिक भेदद्वयं वा साध्यम् इत्यत्र इदमेव वस्तुगत्या विवक्षितम् इत्युक्तं। सदसद्विलक्षणत्वम् इत्यस्य सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभाव रूपधर्मद्वयम् इति अयं कल्पः अत्यन्ताभावघटितः कल्पः। तदाश्रयणे अर्थान्तरदोषः भवति, आरोपयितुं शक्यते, तस्य परिहारश्च वक्तव्यो भवति, परन्तु सः न मुख्यः कल्पः। सत्प्रतियोगिक असत्प्रतियोगिक भेदद्वयं साध्यम् इति भेदघटितकल्पः अन्योन्याभाव घटितपरिष्कारे एव वस्तुतो विवक्षितः। यतोहि सदसद्विलक्षणत्वं, विलक्षणत्वं नाम भेदः। सद्भिन्नत्वे सति असद्भिन्नत्वं, सद्भिन्नत्व असद्भिन्नत्व एतदुभयम् इति वा वक्तव्यं। सद्भिन्नत्व असद्भिन्नत्व एतदुभयम् इति द्वितीयकल्पः अथवा विशिष्टं साध्यते इति पक्षे तृतीयकल्पः सद्भिन्नत्वे सति असद्भिन्नत्वम् इति। तदेव उक्तं सत्प्रतियोगिक असत्प्रतियोगिक भेदद्वयं वा साध्यम् इति। एवं यदा साध्यं निर्दिश्यते तर्हि को विशेषः इति अपेक्षायां मूले उक्तं। तथा च जगतः उभयात्मकत्वे अन्यतरात्मकत्वे वा न तादृग्भेदासंभवेन अर्थान्तर अवकाशः। तादृग्भेदः न सम्भवति इति कृत्वा अर्थान्तरचौद्यस्यैव अवकाशो नास्ति इति मूलकारेण उक्तम्। तत्र उभयात्मकत्वे प्रपञ्चस्य सदसदुभयात्मकत्वं केषाञ्चिन् मते अस्ति, केषाञ्चिन् मते केवल सदात्मकत्वम् अस्ति। माध्वादिमते प्रपञ्चः केवल सदात्मकः। प्रपञ्चः नाम पक्षीभूतप्रपञ्चः। माध्वमते शुक्तिरूप्यं सदात्मकं न असदात्मकम्। पक्षीभूतस्तु प्रपञ्चः अस्माभिः व्यावहारिकप्रपञ्चः इति यः उच्यते स तु माध्वमते सद्रूपः सदात्मकः। शून्यवादिमते असदात्मकः। सदसदात्मकः इति अन्ये केचन वदन्ति। तत् के वदन्ति तथा इत्युक्ते मया मूलव्याख्यानकाले एव उक्तं। न्यायटीका वाचस्पति मतानुसारेण, न्यायटीका वाचस्पति मतं नाम वाचस्पतिः इति अस्माकं भामतीकारः वाचस्पतिरेव। वाचस्पतिमिश्रैः न्याय वार्तिक तात्पर्य टीका इति भाष्यव्याख्या कृता अस्ति। न्यायभाष्यस्य व्याख्या। तत्र न्यायभाष्यस्य साक्षात् व्याख्या न वार्तिक व्याख्या कृता। तत्र तैः न्यायशास्त्र आचार्यत्वेन रूपेण ते सर्वशास्त्रस्यापि आचार्याः, योगशास्त्रस्यापि ते आचार्याः, सांख्यशास्त्रस्यापि आचार्याः, सर्वतन्त्रस्वतन्त्राः वाचस्पतिमिश्राः। एवञ्च न्यायशास्त्रव्याख्यानकाले तैः कश्चित् पक्षः तत्र उल्लिखितः। तत्पक्षानुसारेण सदसदुभयात्मकत्वम् इति लभ्यते प्रपञ्चस्य इति। तत् कथम् इत्युक्ते तैः उक्तं भ्रमविषयीभूतः यः संसर्गः अळीकः तद्विशिष्टरूपेण भ्रमविषयीभूतरजतादिकम् अपि अळीकं तद्वत् प्रपञ्चोऽप्यळीकः इति। इत्युक्ते यः कोऽपि पदार्थः भ्रमस्य विषयः भवितुमर्हति लोके। भ्रमस्य विषयो न भवति इति कश्चित् पदार्थः अस्ति वा? नास्ति किल। तत्र तेषां टीकाकाराणां वाचस्पतिमिश्राणाम् आशयो वर्तते भ्रमे भासमानः यः संसर्गः सः अळीकः इति तेषां मतं। भ्रमे भासमानसंसर्गः अळीकः, अळीको नाम तुच्छः इत्युक्ते शशविषाणतुल्यः असन् इति।
पश्यन्तु नैयायिकमते शुक्तौ इदं रूप्यम् इति भ्रमो यदा भवति तत् रूप्यं भ्रमस्य विषयः। भ्रमविषयीभूतं रूप्यं नैयायिकमते सदेव न तु असत्। कथम् इत्युक्ते अन्यत्र सत्, अन्यत्र वस्तुतो विद्यमानं रूप्यं किल ज्ञानलक्षणा प्रत्यासत्या पुरतो भासते इति तेषां मतं, नैयायिकानां मतं। तत्रापि ज्ञानलक्षणा प्रत्यासत्या भासते इति केचन वदन्ति दोषमात्रेण भासते, दोषमात्रेण। मीमांसकाः अपि तथैव वदन्ति, भट्टमीमांसकाः अन्यत्र विद्यमानम् आपणादिषु विद्यमानं रजतं पुरतो भासते भ्रमदशायां। तत् ज्ञानलक्षणा प्रत्यासत्या भासते इति न। ज्ञानलक्षणा प्रत्यासत्यं न स्वीकुर्वन्ति भट्टाः, परन्तु दोषेण भासते इति। दोषस्य उपयोगस्तु सर्वैः कर्तव्यः भ्रमस्थले, परन्तु दोषस्य कार्यं भिन्नं भिन्नम्। अद्वैतमते अनिर्वचनीयस्य रजतस्य उत्पत्तौ दोषः उपयुज्यते, एवं रीत्या भवति। नैयायिकमते ज्ञानलक्षणा प्रत्यासत्यं ये अभ्युपगच्छन्ति तेषां मते दोषः भ्रमत्वप्रयोजकः। अन्यत्र विद्यमानस्य प्रत्यक्षविषयता ज्ञानलक्षणा प्रत्यासत्या। केषाञ्चिन् मते ज्ञानलक्षणा प्रत्यासत्तिर्न स्वीक्रियते, तैः दोषवशादेव अन्यत्र विद्यमानं रजतम् अत्र प्रत्यक्षतया भासते, प्रत्यक्षविषयता दोषप्रयोज्या इत्येवं विधानि मतानि वर्तन्ते। तदस्तु, प्रकृते नापेक्षते। वाचस्पतिमिश्रैः किमुक्तम्? अन्यत्र विद्यमानस्य वस्तुतो विद्यमानस्य सद्रूपस्य रजतस्य इदं पदार्थेन यः संसर्गः सः अलीकः, तुच्छः इत्युक्तम्। तथा च किं भवति? अलीकः यः संसर्गः तादृशसंसर्गविशिष्टरूपेण रजतस्यापि अलीकत्वं स्वीकर्तव्यम् इति। भ्रमे भासमानस्य पदार्थस्य स्वरूपेण असत्त्वाभावेपि असत् संसर्गविशिष्टरूपेण असत्त्वं वक्तव्यम् इति तैः उक्तम्। इदं यदि उच्यते तर्हि किं भवति? जगति ये यावन्तः पदार्थाः ते सर्वेपि कदाचित् भ्रमस्य विषयाः भवितुमर्हन्ति। यदा ते भ्रमस्य विषयाः भवन्ति तदा असत् संसर्गविशिष्टस्तु भवति। असत् संसर्गविशिष्टरूपेण तस्य असत्त्वमस्ति, स्वरूपेण च सत्त्वमप्यस्ति। एवञ्च जगतीतले विद्यमानानां सर्वेषां पदार्थानाम् एवं निरूप्यमाणे स्वरूपेण सत्त्वं, भ्रमे भासमानतया भ्रमीय असत् संसर्गविशिष्टरूपेण असत्त्वं च इति अस्ति। तस्मात् किं भवति? सदसदात्मकं सर्वोऽपि प्रपञ्चः सदसदात्मकः इति कश्चित् पक्षः एवं रीत्या महता यत्नेन अन्विष्य आनीतः। अन्यत्र कुत्रापि नास्ति प्रपञ्चस्य सदसदात्मकत्वम् इति कोऽपि वादी न वदति। असत्त्वं वदन्तः वर्तन्ते शून्यवादिनः, ज्ञानात् बहिरसत्त्वं वदन्ति विज्ञानवादिनः, सत्त्वं वदन्ति माध्वाः। एवं रूपेण मतानि भवन्ति। एवञ्च सत्त्वं वा भवतु असत्त्वं वा भवतु सदसत्त्वं वा भवतु सिद्धसाधनं न भवति। अस्माकं मते सिद्धसाधनम् उद्भावयितुं न शक्यते, अतः अस्माभिः सदसत् विलक्षणत्वं साध्यते। विमते प्रपञ्चे सद्भिन्नत्वे सति असद्भिन्नत्वं यदा वयं साधयामः तदानीं प्रपञ्चस्य सद्रूपत्ववादिनां मतम् आदाय अर्थान्तरं वा सिद्धसाधनं वा प्रष्टुं न शक्यते। असत्त्वं ये मन्यन्ते तन्मतमादायापि न वक्तुं शक्यते। सदसद् उभयात्मकत्वं ये वदन्ति तन्मतमादायापि सिद्धसाधनं वा अर्थान्तरं वा प्रष्टुं न शक्यते इति कृत्वा उभयात्मकत्वे अन्यतरात्मकत्वे उभयथापि अयं दोषो नास्ति इति
इति इदं सदसदात्मकत्वपक्षः किञ्चित् विस्तरेण उक्तः तावदेव। अयं विषयस्तु सूक्ष्मरूपेण तदानीमेव मया उक्तः आसीत् मूलव्याख्यानकाले, इदानीं किञ्चित् विशेषेण उक्तं तावदेव। ततः परं सत्त्वं कथं निवेशनीयम् इति कश्चन विचारः विशिष्य कर्तव्यः। सदसद्विलक्षणत्वम् इत्यत्र सत्त्वं कालत्रय अबाध्यत्वं सत्त्वम् इत्युक्तम्। कालत्रय अबाध्यत्वं सत्त्वं तर्हि सत्त्वात्यन्ताभावः नाम कालत्रय अबाध्यत्वरूप सत्त्वस्य अत्यन्ताभावः। कालत्रय अबाध्यत्वरूपं यत् सत्त्वं तत् ब्रह्मणि अस्ति, तदभावः अत्र साध्यते इति वक्तव्यं स्यात्। एवं यदि उच्यते तर्हि इतरांशवैयर्थ्यम् इति कश्चन दोषः उद्भाव्यते। इतरांशवैयर्थ्यम् अत्र अस्माभिः विषयद्वयं साधयितुं यत्नः कर्तव्यः। पञ्चममिथ्यात्वलक्षणापेक्षया वैलक्षण्यं वक्तव्यम्, इतरांशवैयर्थ्यं च परिहरणीयं, तथा सत्त्वस्य निवेशः कर्तव्यः। तत्र पञ्चममिथ्यात्वे मिथ्यात्वस्वरूपं सद्विलक्षणत्वम् इत्यस्ति। तत्रापि सद्विविक्तत्वं नाम सद्विलक्षणत्वं। तत्र सत् प्रतियोगिकभेदः सद्विलक्षणत्वं नाम सत् प्रतियोगिकभेदः इत्युक्ते सत्पदार्थः प्रतियोगी, सत्त्वं प्रतियोगितावच्छेदकं। तत् प्रतियोगितावच्छेदकीभूतं सत्त्वं किम् इति पृष्टे कालत्रयाबाध्यत्वम् इति उच्यमाने प्रथमलक्षणात् वैलक्षण्यं न स्यात्। अतः तत्रत्य सत्त्वं प्रकारान्तरेण परिष्कृतमेव। सत्त्वञ्च अत्र प्रमाणसिद्धत्वं, तस्मात् प्रथममिथ्यात्वापेक्षया वैलक्षण्यमस्ति तत्रैव निरूपितम्। प्रमाणत्वञ्च दोष असहकृतज्ञानकरणत्वम् एवञ्च प्रमाणसिद्धत्वं नाम दोष असहकृतज्ञानकरणजन्यज्ञानविषयत्वं। प्रमाणसिद्धत्वं सत्त्वं, तद्भिन्नत्वं मिथ्यात्वम्, एवञ्च दोष असहकृतज्ञानकरणजन्यज्ञानविषयभिन्नत्वं मिथ्यात्वम् इति पञ्चमं स्वरूपं। दोष असहकृतज्ञानकरणजन्यज्ञान इत्यादि विशिष्य निवेशापेक्षया दोष अनिरूपकं यत् ज्ञानकरणं तज्जन्यज्ञानविषये भिन्नत्वं। दोष अनिरूपकं यत् ज्ञानकरणं, दोष अनिरूपकं यत् ज्ञानकरणं तादृशज्ञानकरणजन्यज्ञानविषये भिन्नत्वम् इति परिष्कर्तव्यम् इति तात्पर्यं तत्रैव इति उक्त्वा ततः वैलक्षण्यम् अस्य सम्पादितं। प्रथममिथ्यात्वस्य वैलक्षण्यं सिद्धं। परन्तु इदानीमपि सत्त्वं प्रथममिथ्यात्वघटकतया निवेशितं सत्त्वं किम् इति वक्तव्यम्। सत्त्वं नाम कालत्रयाबाध्यत्वम् इति अत्र उक्तमस्ति। कालत्रय इत्यत्रापि कालत्रयम् इति न निवेश्यते, कालानवच्छिन्नम् अबाध्यत्वम् इत्यर्थः। तत्र त्रित्वेन कालस्य प्रवेशे प्रयोजनं नास्ति, यतः कालत्रयम् इति विशिष्य निवेशो नास्ति, किन्तु काल अनवच्छिन्नम् अबाध्यत्वम् इत्यर्थः। तथा च सत्त्वाभावो नाम अबाध्यत्वाभावः। एवं खलु अबाध्यत्वं कालत्रय अबाध्यत्वरूपं यत् सत्त्वं तदभावः सत्त्वाभावः। अबाध्यत्वाभावः तर्हि अबाध्यत्वप्रतियोगिक अत्यन्ताभाववत्वम् इदमेव सत्त्वात्यन्ताभावः। तर्हि बाध्यत्वम् इति निवेशयितुं शक्यते खलु। बाध्यत्वम् इति वक्तव्ये अबाध्यत्व अभावः। बाध्यत्वेन निवेशापेक्षया अबाध्यत्वाभावत्वेन निवेशे गौरवं भवति। गौरवं भवति इत्येकम्। अपि च बाध्यत्वमेव मिथ्यात्वम् इति वक्तुं शक्यम्। एवञ्च मिथ्यात्वलक्षणे मिथ्यात्वं प्रविष्टम्।
आत्माश्रयः बाध्यत्वमेव मिथ्यात्वम् इति अन्यत्र निरूपितमस्ति। ज्ञाननिवर्त्यत्वं बाध्यत्वं बाध्यत्वस्य रूपद्वयं प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वं बाध्यत्वम् अथवा ज्ञाननिवर्त्यत्वं बाध्यत्वम् इदमेव मिथ्यात्वम् इति वक्तुं शक्यम्। इति स्थिते मिथ्यात्वलक्षणे मिथ्यात्वं प्रविष्टम् इव जातम्। इव इति न तथैव जातं बाध्यत्वस्य अत्र प्रवेशनीयत्वात्। तर्हि बाध्यत्वमेव मिथ्यात्वम् इति वक्तुं यदा शक्यते तर्हि बाध्यत्वघटितम् अन्यत् किञ्चित् स्वरूपं किमर्थं वक्तव्यं, व्यर्थं किल तत् इति। तदानीम् उच्यते तथा न आत्माश्रयरूपदोषो वारयितुं शक्यते, यतोहि बाध्यत्वं नाम अन्यत् बाध्यत्वं निवेश्यते। आत्माश्रयः कदा स्यात्, स्वमेव स्वस्मिन् प्रविष्टं चेत् आत्माश्रयो भवति। एवञ्च प्रथममिथ्यात्वमेव बाध्यत्वम् इत्यनेन यदि स्वीक्रियते तर्हि प्रथममिथ्यात्वस्य स्वरूपे प्रथममिथ्यात्वमेव प्रविष्टम्। बाध्यत्वम् इत्युक्ते मिथ्यात्वस्य यत्किमपि स्वरूपं वक्तुं शक्यते बाध्यत्वं। प्रश्नः कः अस्ति, मिथ्यात्वस्वरूपे सत्वं प्रविष्टं, सत्वं च बाध्यत्वघटितं, बाध्यत्वं च मिथ्यात्वं, तर्हि मिथ्यात्वस्वरूपं मिथ्यात्वलक्षणे प्रविष्टम् इति आत्माश्रयः। तस्य परिहारः चिन्त्यते। सत्यं मिथ्यात्वलक्षणे मिथ्यात्वं प्रविष्टं, परन्तु प्रविष्टं मिथ्यात्वम् अन्यत् मिथ्यात्वम्। एवमस्तु ज्ञाननिवर्त्यत्वरूपं बाध्यत्वं सदसद्विलक्षणत्वरूपं मिथ्यात्वस्वरूपे प्रविष्टम्। सदसद्विलक्षणत्वरूपम् एकं मिथ्यात्वं, तस्मिन् मिथ्यात्वे प्रविष्टं यत् बाध्यत्वम् इत्युक्ते सत्त्वस्वरूपघटकतया प्रविष्टं यत् बाध्यत्वं तद् बाध्यत्वं सदसद्विलक्षणत्वं न, किन्तु ज्ञाननिवर्त्यत्वम्। इदानीम् आत्माश्रयो वारयितुं शक्यते, इतरांशवैयर्थ्यं तु भवति। सम्यक् ज्ञातव्यम्, आत्माश्रयस्तु वारयितुं शक्यते। आत्माश्रयस्तु कदा भवति, स्वमेव स्वस्मिन् प्रविष्टं चेदेव आत्माश्रयः। अन्यत् किञ्चित् प्रविष्टं चेत् आत्माश्रयः इति दोषो नास्ति। एवञ्च ज्ञाननिवर्त्यत्वरूपबाध्यत्वाभावः सत्वं। ब्रह्मणि सत्वं नाम ज्ञाननिवर्त्यत्वरूपबाध्यत्वाभावः। ब्रह्मणि ज्ञाननिवर्त्यत्वं नास्ति, तर्हि ज्ञाननिवर्त्यत्वरूपबाध्यत्वाभावः ब्रह्मणः सत्वं, तदभावः अत्र सत्त्वात्यन्ताभावः। प्रथममिथ्यात्वे लक्षणे प्रविष्टः यः सत्त्वात्यन्ताभावो नाम इदमेव इति यदा उच्यते तदा यद्यपि आत्माश्रयो वारयितुं शक्यते तथापि इतरांशवैयर्थ्यं भवत्येव। यतोहि ज्ञाननिवर्त्यत्वम् इत्येव एकं मिथ्यात्वलक्षणं भवितुमर्हति खलु। इति स्थिते ज्ञाननिवर्त्यत्वरूपसत्त्वात्यन्ताभाववत्वे सति असत्त्वात्यन्ताभावः इति किमर्थम्? ज्ञाननिवर्त्यत्वम् इत्यस्यैव यथा अन्यत्र अतिव्याप्त्यादिकं न भवति तथा परिष्कारः कृतः। इति स्थिते अवशिष्टं सर्वं व्यर्थम् इति। अपि च ज्ञाननिवर्त्यत्वं तत्र तथा परिष्कृतमस्ति यथा असति तस्य अतिव्याप्तिर्नास्ति। ज्ञाननिवर्त्यत्वम् इत्युक्ते ज्ञानप्रयुक्त अवस्थितिसामान्यविरहप्रतियोगित्वं ज्ञाननिवर्त्यत्वम् इति परिष्कृतम्। इदानीम् असति अतिव्याप्तिर्नास्ति, यतोहि असतस्तु यः अत्यन्ताभावः सः ज्ञानप्रयुक्तो न। असतः अत्यन्ताभावप्रतियोगित्वमस्ति, परन्तु तत् ज्ञानप्रयुक्त अवस्थितिसामान्यविरहप्रतियोगित्वम् असतः नास्ति। अतः असति यथा अतिव्याप्तिर्नास्ति तथा ज्ञाननिवर्त्यत्वं परिष्कृतमस्ति। तादृशं ज्ञाननिवर्त्यत्वम् अत्र लक्षणे घटकीकृतमस्ति। इति स्थिते पुनः असतः वारणाय असत्त्वात्यन्ताभावः इति दलान्तरं व्यर्थं, तदपि व्यर्थमेव स्यात्। इदानीम् इतरांशवैयर्थ्यं परिहर्तुं किञ्चित् चिन्त्यते। सत्यं तथापि धूमप्रागभावे धूमरूपविशेषणस्य इव विशेषणस्य यथा वैयर्थ्यं नास्ति तथा अत्रापि वैयर्थ्यं वारयितुं शक्यते इति। यतोहि एवमस्ति, विशेष्यांशस्य वैयर्थ्यं न प्रष्टव्यम् इत्यस्ति।
विशेष्यांशस्य वैयर्थ्यं न प्रष्टव्यम्। सत्त्वात्यन्ताभाव विशिष्ट असत्त्वात्यन्ताभाव खलु लक्षणं। तत्र असत्त्वात्यन्ताभावांशः व्यर्थः स्यात् इति भवता उक्तं। तथा न, असत्त्वात्यन्ताभावः विशेष्यांशः। विशेष्यांशस्य वैयर्थ्यं न प्रष्टव्यम्। यथा धूमप्रागभावात् इति कश्चित् वह्निसाधनाय हेतुं प्रयुङ्क्ते इति मन्यताम्। पर्वतो वह्निमान् धूमात् इति वक्तव्ये पर्वतो वह्निमान् धूमप्रागभावात् इति प्रयुङ्क्ते। पर्वतः इति मास्तु, धूम अस्तु, कुत्रापि पक्षस्तु द्रष्टव्यः। धूमप्रागभावेनापि वह्निः साधयितुं शक्यते। यत्र धूमप्रागभावः अस्ति तत्र अवश्यं वह्निर्भवति खलु। धूमप्रागभावः अस्ति इत्यस्य कोऽर्थः, इह धूमो भविष्यति इति प्रतीतिसाक्षिकः किल धूमप्रागभावः। धूमप्रागभावः केनचित् परम्परासम्बन्धेन पर्वते वक्तव्यः। यतः मया किमर्थम् उक्तं, धूमप्रागभावः धूमावयवे तिष्ठति। धूमावयवे विद्यमानः धूमप्रागभावः पर्वते आनेतव्यः, अथवा धूमावयवान्तर्भावेण व्याप्तिर्वक्तव्या, यथा कथञ्चित् वक्तव्यम्। अस्तु नाम धूमप्रागभावस्य वह्निसाधकत्वम् अस्ति। यत्र धूमप्रागभावः तत्र वह्निः इति। धूमप्रागभावः धूमावयवे भवति, तत्र संयोगेन वह्निर्भवितुमर्हति, क्लेशो नास्ति। एवञ्च धूमप्रागभावोऽपि वह्निसाधकः। यथा धूमस्य वह्निसाधकत्वं तथा धूमप्रागभावस्यापि वह्निसाधकत्वम् अस्ति इति सम्मतम्। परन्तु कश्चित् पृच्छेत्, वह्निमान् धूमात् इत्येव पर्याप्तं खलु, धूमप्रागभावात् इति किमर्थम्? धूमात् इत्येन धूमेनैव वह्निसाधनसम्भवे, धूमप्रागभावात् इति व्यर्थं खलु इति पृष्टे तं प्रति वक्तव्यं न। एवम् अत्र वैयर्थ्यं न प्रष्टव्यं। यतोहि धूमप्रागभावः इत्यत्र प्रागभावः विशेष्यं भवति, विशेष्यविधया प्रविष्टः। विशेष्यांशस्य वैयर्थ्यं न प्रष्टव्यं। यतः धूमः किमर्थम् इति प्रष्टव्यं, तत्तु वक्तुं शक्यते। प्रागभावात् इत्युक्ते हेतुः न भवति। वह्निमान् प्रागभावात् इत्युक्ते व्यभिचारी हेतुः। अतः कस्य प्रागभावः इति वक्तव्यं खलु, अतः धूमस्य प्रागभावः इत्युक्तं। प्रागभावांशस्तु विशेष्यं खलु, धूमप्रागभावः इति हेतुः। प्रागभावस्य विशेष्यत्वादेव विशेष्यांशे वैयर्थ्यं न पृच्छ्यते इति कृत्वा, यथा धूमप्रागभावस्यापि सद्धेतुत्वम् अङ्गीकृतं, तद्वदेव अत्रापि साध्यस्वरूपे सत्त्वात्यन्ताभाव विशिष्ट असत्त्वात्यन्ताभावः साध्यत्वेन यदा निर्दिश्यते तदा असत्त्वात्यन्ताभावस्य विशेष्यांशत्वात् तत्र वैयर्थ्यं न प्रष्टव्यम् इति मध्ये अवान्तरशङ्का। तत्र उच्यते इदमपि असङ्गतमेव। यतोहि कथञ्चित् तत्र कस्मिंश्चित् पक्षे तथा सम्भवेपि सर्वस्मिन् पक्षे न सम्भवति। यतोहि द्वितीयकल्पे विशेषणविशेष्यभाव एव नास्ति। सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूप धर्मद्वयम् इति खलु द्वितीयपक्षः। तत्र विशेषणविशेष्यभाव एव न विवक्षितः इति एकम्। तृतीयपक्षे विशेषणविशेष्यभावो विवक्षितश्चेदपि तत्र असत्त्वात्यन्ताभावस्यैव विशेष्यत्वम् इत्यत्र नियामकं किमपि नास्ति। विशिष्टम् इति पक्षेपि सत्त्वात्यन्ताभाव विशिष्ट असत्त्वात्यन्ताभावः इति वा असत्त्वात्यन्ताभाव विशिष्ट सत्त्वात्यन्ताभाव इति वा साध्यं निर्देष्टुं शक्यम्। एवञ्च धूमप्रागभाववत् इदं न। धूमप्रागभावादित्यस्य धूमप्रागभावस्य पदार्थस्य स्थितिः कीदृशी, तत्र प्रागभावस्यैव विशेष्यत्वम् इति नियमो वर्तते। एवं खलु, प्रागभावः कदाचित् विशेष्यं कदाचित् विशेषणम् इति न। अत्र तु सत्त्वात्यन्ताभाव विशिष्ट असत्त्वात्यन्ताभाव इति वा असत्त्वात्यन्ताभाव विशिष्ट सत्त्वात्यन्ताभाव वा इत्यत्र किमपि नियामकं नास्ति। तस्मात् एवं रूपेण परिहारः न कर्तुं शक्यते इत्येवं स्थितिरस्ति। तथा च ज्ञाननिवर्त्यत्वम् इत्येतावतः एव अंशस्य पक्षे साध्यमानत्वे मिथ्यात्वम् आयात्येव। ज्ञाननिवर्त्यत्व साधनमात्रेणैव यदा पक्षस्य विमतस्य प्रपञ्चस्य मिथ्यात्वं साधयितुं शक्यते
तस्यां दशायां ज्ञाननिवर्त्यत्व घटित असत्व अत्यन्ताभाव विशिष्ट न न ज्ञाननिवर्त्यत्व घटित सत्व अत्यन्ताभावः विशिष्ट असत्वात्यन्ताभाव रूपस्य मिथ्यात्वलक्षणस्य शेषांशवैयर्थ्यमेव इति स्थिते अत्र समाधानं दीयते। समाधानं किञ्चित् विचित्रमस्ति। अत्र सत्वं कथं निवेशनीयम् इत्युक्ते तत्र अनेके अंशाः द्रष्टव्याः। सिद्धसाधनादिकं न भवेत्, उभयवादी मते प्रसिद्धिर्भवेत्, प्रसिद्धिर्भवेत् सिद्धसाधनं न भवेत् इत्यस्य कोऽर्थः अस्माभिः निर्दिश्यमानः धर्मः कुत्रचित् प्रसिद्धो भवेत्, पक्षे न प्रसिद्धो भवेत्। एवं किल? कुत्रापि न प्रसिद्धं चेत् साध्या प्रसिद्धिः, पक्षे एव प्रसिद्धं चेत् सिद्धसाधनं। तर्हि साध्यं तथा निर्देष्टव्यं यत् अन्यत्र प्रसिद्धं पक्षे तु न प्रसिद्धं, पक्षे पूर्वपक्षिणः न सिद्धं। केनापि मानेन पूर्वपक्षिणां पक्षे पूर्वपक्षिणां मतरीत्या इदं पक्षे न प्रसिद्धम्, एवं रूपेण सः धर्मः भवेत्। तस्य पक्षे यदा साधनं क्रियते तदा पक्षस्य मिथ्यात्वं च सिद्ध्येत्, अन्यथा अर्थान्तरं भवति। सः धर्मः पक्षे आनीतः परन्तु पक्षस्य मिथ्यात्वं न आगतम् इत्युक्ते अर्थान्तरदोषो भवति। एवञ्च साध्या प्रसिद्धिं वारयित्वा साध्या प्रसिद्धिं सिद्धसाधनम् अर्थान्तरं च वारयन् कथं निर्दिशेत्, साध्यं निर्दिशेत् इत्युक्ते एवं निर्देष्टव्यम् इति उक्त्वा किञ्चित् उच्यते। सत्यं सर्वं वाच्यम् इत्याकारकम् एकं ज्ञानं। सत्यं सर्वं वाच्यम् इत्याकारकस्य पराभ्युपगतस्य ज्ञानस्य यद् विषयत्वं तत् तद्व्यक्तित्वावच्छिन्न प्रतियोगिताकभेदः निवेशनीयः। तदादाय विषयत्वम् आदाय तद्व्यक्तित्वावच्छिन्न प्रतियोगिताकभेदः निवेशनीयः। अयमेव सद्भेदः इति। सद्भेदः अथवा सत्त्वात्यन्ताभावः। विवृणोमि, पश्यन्तु। अत्र अत्यन्तं किमपि कृत्रिमं क्रियते इति न चिन्तनीयम्। एवम् आशयः अस्ति। सत्यम् इति किम् उच्यते पूर्वपक्षिणा अथवा अस्माभिः? सत्यम् इति किम् उच्यते? कः पदार्थः उच्यते इत्युक्ते सत्यम् इत्याकारकबुद्धेर्विषयः सत्यम्। एवं खलु? सत्यम् इत्याकारकबुद्धेर्विषयः सत्यम् इत्येव। जगत् सत्यं न इत्यस्माभिः साधनीयम्। तर्हि सत्यम् इत्याकारिका या बुद्धिः तव वर्तते तस्याः बुद्धेर्यो विषयः तद् भिन्नत्वं प्रपञ्चे साध्यते चेत् मिथ्यात्वं लभ्यते खलु? सत्यम् इति तव या बुद्धिः यद्विषयिणी, प्रपञ्चमात्रविषयिणी, प्रपञ्चे इत्युक्ते पक्षीभूतप्रपञ्चमात्रविषयिणी, प्रातिभासिकपदार्थास्तु पक्षे न वर्तन्ते। नियदादिप्रपञ्चस्तु पक्षान्तर्गतः अस्ति। तत्र सर्वत्र तव सत्यम् इति बुद्धिर्भवति। तादृशबुद्धिविषयत्वं पक्षीभूतेषु वियदादिपदार्थेषु सर्वत्र तव सम्मतमस्ति। तादृशबुद्धिविषयत्वं यत्र यत्र तव सम्मतं तद् भिन्नत्वं यदा साध्यते तदा इदं सत्यम् इदम् इत्युक्ते सिद्धसाधनं न भवति। यथा सत्यमित्याकारकबुद्धिविषयत्वं खलु तत्र सिद्धं। घटपटादिषु वेदादिषु सत्यमित्याकारकबुद्धिविषयत्वं खलु परमते सिद्धं, न तु विषयभिन्नत्वम् अथवा विषयत्व अत्यन्ताभावो वा परमते न सिद्धः इति कृत्वा सिद्धसाधनं न भवति। साध्य अप्रसिद्धिरपि न भवति। यतः सत्यमित्याकारकबुद्धिविषयत्वं कुत्रचित् तस्य प्रसिद्धं, तदभावः अन्यत्र शशविषाणादौ अथवा शुक्तिरूप्यादौ तस्य प्रसिद्धः अस्ति। अप्रसिद्धिस्तु नास्ति, धर्मस्य अप्रसिद्धिर्नास्ति, सिद्धसाधनता नास्ति, अर्थान्तरतापि नास्ति। यतः एतत् सत्यम् इत्याकारकबुद्धिविषयभिन्नत्वं यदा साध्यते तदा अवश्यं मिथ्यात्वं विना अयं धर्मः पक्षे न पर्यवस्यति इति कृत्वा अर्थान्तरता अपि नास्ति
इति आशयः। अनेन आशयेन इदम् एवं निर्देशं करोति आचार्यः। तत्र इतोपि किञ्चित् चिन्तनीयम्। सत्यं सर्वं वाच्यम् इति प्रयुक्तं। सत्यं सर्वं वाच्यम्। अत्र वाच्यम् इति वा ज्ञेयम् इति वा भवतु, तत्र तात्पर्यं नास्ति। कश्चित् केवलान्वयी धर्मः वक्तव्यः इत्येव। सर्वत्र विद्यमानः कश्चन धर्मः अपेक्षितः वाक्यस्य पूरणाय। सत्यं सर्वं वाच्यम् इति साध्यं यदा निर्दिश्यते तदा उभयवादिसम्मतं भवेत्। इदानीम् एतावता निरूपणेन मया किमुक्तं, प्रतिपक्षिणः रीत्या इदं प्रसिद्धमस्ति, सम्यक् अर्थान्तरं नास्ति, मिथ्यात्वम् अर्थान्तरं नास्ति, सिद्धसाधनं नास्ति इति सर्वम् उक्तं। परन्तु अद्वैतिनाम् इदं प्रसिद्धं भवति वा? सत्यं सर्वं वाच्यम् इति बुद्धिः अद्वैतिनां रीत्या प्रसिद्धा भवति वा? सर्वं सत्यं नास्ति किल अद्वैतिनां मते। सर्वं सत्यं नास्ति। तर्हि सत्यं सर्वं वाच्यम् इति इयं धीः अद्वैतमते भवति वा? न भवति किल। तर्हि अद्वैतिना यत् साध्यं प्रदर्श्यते तद् अद्वैतिनामेव अप्रसिद्धं चेत् अयुक्तं स्यात् इति शङ्का भवति। तत्र उच्यते तथा न, अद्वैतिनामपि इदं प्रसिद्धमेव। परन्तु कथम् इत्युक्ते अद्वैती सत्यं सर्वं वाच्यम् इति कथयन्, सर्वम् इत्युक्ते सर्वं न, ब्रह्मैव एकमेव सर्वं। सत्यं सर्वं वाच्यम् इति श्रुते सत्यं सर्वं वाच्यं, वाच्यं वाच्यं ज्ञेयम् इति किमपि भवतु। अत एव मया उक्तं वाच्यमिति तात्पर्यं नास्ति, वाच्यत्व उपलक्षितं, ज्ञेयत्व उपलक्षितम् इति किमपि भवतु। अस्माद् वाक्यात् ब्रह्ममात्रविषयक निर्विकल्पकबोधः अद्वैतिनः भवति, एवं स्वीकर्तव्यम्। एवं यतोहि सत्यं सर्वम् इत्यनेन एकमात्रं सत्यमस्ति। अद्वैतिनां रीत्या एकमात्रं किल सत्यम्, अन्यत् किमपि सत्यं न। एवञ्च सर्वम् इति कथनेनापि सर्वं न, एकमात्रं सत्यं। तथा च अद्वैतिनां रीत्या इदम् अखण्डाकारवाक्यमिव, अखण्डाकारवाक्यमेव इति स्वीकर्तव्यम्। सत्यब्रह्ममात्रविषयकधीः अस्माद् वाक्यात् अद्वैतिनः भवति। इदमेकं वाक्यं तावदेव। वाक्यं पूरणीयम् इति कृत्वा वाच्यम् इति योजितं तावदेव। पदार्थोपस्थितिर्न पर्याप्ता, वाक्यार्थबोधः अपेक्षते। तदा एव निर्विकल्पकशाब्दबोधः इति निरूपणीयम्। अद्वैतिनां रीत्या अत्र निर्विकल्पकशाब्दबोधः, द्वैतिनां रीत्या यथाश्रुतशाब्दबोधः। सत्यं सर्वं वाच्यं, सम्यगेव सः अङ्गीकरोति खलु। सत्यं सर्वं वाच्यं भवति अथवा ज्ञेयं भवति, सम्यगेव इति सः वदति। वयमपि सम्यगेव इति वदामः। कथं? सत्यं सर्वम् एकमेव ब्रह्म, तद् वाच्यं वा इत्युक्ते वाच्यत्, मया उक्तं वाच्यम् इत्यत्र तात्पर्यं नास्ति, वाच्यत्व उपलक्षितम् इति भवतु। एवञ्च किं जातम्, एतादृश सत्यं सर्वं वाच्यम् इत्याकारक बुद्धिः अद्वैतिनः ब्रह्ममात्रविषयिणी, द्वैतिनस्तु सर्वघटपटादिविषयिणी बुद्धिर्जायते। तत्र सर्वम् इति किमर्थम् इत्युक्ते व्यापकतालाभाय उच्यते, अत्र सर्वम् उच्यते। क्रमेण अहं वदामि। सत्यं सर्वं वाच्यमित्याकारकस्य पराभ्युपगतस्य ज्ञानस्य यद्विषयत्वम् अस्मद्रीत्या ब्रह्ममात्रे तदस्ति, पररीत्या सर्वत्र अस्ति, ब्रह्मण्यप्यस्ति, प्रपञ्चेप्यस्ति। इदं यत् विषयत्वं तत् स्वीक्रियताम्। विषयत्वम् इत्युक्ते अद्वैतिनः रीत्या ब्रह्मणि, द्वैतिनः रीत्या सर्वत्र प्रपञ्चे ब्रह्मणि च, तादृशविषयत्वं तद्व्यक्तित्वेन स्वीकर्तव्यम्। किमर्थम् इत्युक्ते अन्यथा गौरवं भवति। प्रतियोगितावच्छेदकगौरववारणाय सत्यं सर्वं वाच्यमित्याकारकपराभ्युपगतज्ञानविषयत्वावच्छिन्नभिन्नत्वम् इत्युक्ते गौरवं स्यात् इति कृत्वा सत्यं सर्वं वाच्यमित्याकारकज्ञानविषयत्वम् एकं ज्ञानं स्वीक्रियताम्। सत्यं सर्वं वाच्यम् इति मया उक्तम्। इदानीम् एकं ज्ञानम् उत्पन्नं खलु, तद् ज्ञानविषयत्वम् एकं लभ्यते खलु, तत् स्वीक्रियताम्। तादृशविषयत्वं तद्व्यक्तित्वेन स्वीकृत्य तद्व्यक्तित्वावच्छिन्नप्रतियोगिताकभेदः सद्भेदः इत्युच्यते। सद्भिन्नत्वं नाम सत्यम् इत्याकारकज्ञानविषयभिन्नत्वं, तावदेव उक्तं। सत्यम् इत्याकारकज्ञानम् इत्युक्ते कश्चन वाक्यार्थबोधः वक्तव्यः। वाक्यार्थबोधः वक्तव्यश्चेत् उद्देश्यविधेयभावः अपेक्षते इति कृत्वा सत्यं सर्वं वाच्यम् इत्युक्तं तावदेव।
वाच्यम् इति अनुपादाने वाक्यार्थबोधो न भवति। सत्यं सर्वम् इत्युक्ते वाक्यं पूर्णं नास्ति खलु, अतः वाक्यं पूरणीयमिति कृत्वा वाच्यम् इत्युक्तं तावदेव। तत्रापि सत्येषु सर्वत्र विद्यमानः कश्चन धर्मः वक्तव्यः इति कृत्वा वाच्यम् इत्युक्तं, वाच्यत्वम् उपस्थापयितुं वाच्यम् इत्युक्तं तावदेव। यत्किञ्चित् सत्यमादाय बुद्धेर् विषयता पर्यवसानं न भवेत् इति कृत्वा सर्वम् इत्युक्तम्, अथवा सत्यम् इत्याकारक यत्किञ्चित् बुद्धिः तद्विषयत्वं घटे अस्ति, तद्भिन्नत्वं पटे सिद्धम् इति सः वदेत् इति पुनः सिद्धसाधनं भवति। अतः सर्वम् इति सार्थकम्। सत्यं सर्वम् इत्युक्ते इतः परं किमपि अवशिष्यते वा नास्ति। तद्विषयत्वं कुत्र अस्ति तव ब्रह्मणि प्रपञ्चे च। मया किं क्रियते तद् भिन्नत्वं प्रपञ्चे साध्यते। इदानीं तव सिद्धं नास्ति, इदं नूतनं वर्तते इति सिद्धसाधनं न प्रष्टव्यं। मिथ्यात्वम् अनादाय इदं साध्यं पक्षे नागच्छति इति आशयः। असत्यपि गच्छति, अतः असद्वारकं विशेषणम् अपेक्षते। सत्यं सर्वं वाच्यम् इत्याकारकधी विषय भिन्नत्वम् असति वर्तते इति कृत्वा असद्भिन्नत्वम् इति द्वितीयं दलं सार्थकमस्ति। एवं स्थापितं वर्तते। सर्वम् इति मया उक्तं व्यापकतालाभाय। तदनुपादाने सत्यं वाच्यम् इत्युक्ते यत्किञ्चित् सत्यं, सत्यम् इत्याकारक बुद्धि विषयः यत्किञ्चित् गृह्येत। यत्किञ्चित् इत्युक्ते घटः, तद्विषयत्वं घटे अस्ति, विषयभिन्नत्वं कुत्र अस्ति पटे सिद्धम् इति सिद्धसाधनता स्यात्। तत् मास्तु इति कृत्वा सत्यं सर्वं वाच्यम् इत्याकारक बुद्धिः स्वीकृता। तादृशबुद्धिविषयता पररीत्या ब्रह्मणि जगति च वर्तते। सत्यत्वप्रकारकज्ञानविषयता असद्व्यावृत्ते सर्वत्र अस्ति परमते। तादृशविषयत्वावच्छिन्नप्रतियोगिताकभेदः अस्माभिः प्रपञ्चे साध्यते। तत्र विषयत्वावच्छिन्नप्रतियोगिताकभेदः इत्युक्ते किञ्चित् गौरवं भवति। विषयत्वस्य प्रतियोगितावच्छेदकत्वापत्या गौरवं स्यात्। विषयत्वावच्छिन्नप्रतियोगिताकभेदः विषयत्वं प्रतियोगितावच्छेदकं भवति, विषयतात्वं प्रतियोगितावच्छेदकतावच्छेदकं भवति। एवं रीत्या गौरवं स्यात् कृत्वा तद्व्यक्तित्वेन विषयत्वं गृहीत्वा प्रतियोगितावच्छेदकतावच्छेदकगौरवं मास्तु। विषयत्वमेव प्रतियोगितावच्छेदकं, प्रतियोगितावच्छेदकता विषयत्वे अस्ति, प्रतियोगितावच्छेदकतावच्छेदकं तद्व्यक्तित्वम् इति अवच्छेदकतावच्छेदकगौरवं वारयितुं तद्व्यक्तित्वेन निवेशः इत्युक्तम् इति। इदानीं सिद्धसाधनं नास्ति, यतः एतादृशभेदस्य वियदादौ आकाशे परैः अङ्गीकारो नास्ति। तत्र सर्वत्रापि सत्त्वप्रकारकधी विशेष्यत्वमेव तस्य मते अस्ति इति कृत्वा तद्भिन्नत्वं नास्ति। अस्मद्रीत्या तु एकत्रैव सत्यत्वम् अस्ति इति कृत्वा एतद् वाक्यजन्य निर्विकल्पकज्ञानीय विषयता स्वीकर्तव्या। सा शुद्धे ब्रह्मण्येव। यतः सत्यं सर्वम् इति उच्यमानेपि तदेव अस्ति, एकमेव अस्ति इति कृत्वा निर्विकल्पकज्ञानम् अस्माकं जायते इतः। एतत् तात्पर्यानुसारेण निर्विकल्पकज्ञानं जायते इति वक्तव्यं। तथा च शुद्धे एव तद्विषयता। अतः तदन्यस्मिन् सर्वत्र मिथ्यात्वम् अस्माभिः साधयितुं शक्यते। सर्वत्र उक्तभेदलाभः भवति, असत्यपि भवति। अतः तद्वारणाय विशेषणान्तरं निवेश्यते। अतः तस्यापि सार्थक्यमस्ति। अत्र अस्मद्रीत्या निर्विकल्पकज्ञानं खलु वक्तव्यं, तदा एव निर्विकल्पकज्ञानविषयता शुद्धे इति वक्तुं शक्यते। सत्यं सर्वं वाच्यम् इत्याकारकज्ञानायतन इत्येतद् वाक्यजन्यज्ञानविषयता शुद्धे ब्रह्मण्यस्ति, तद्भिन्नत्वम् अन्यत्र सर्वत्र इति खलु योजनीयं। तर्हि एतद् वाक्यजन्यज्ञानविषयत्वम् अस्मद्रीत्या शुद्धे ब्रह्मण्येव भवेत्, तदा एव अस्माकम् इष्टसिद्धिः। अत एव सत्यं सर्वं वाच्यम् इति वाक्यम् उपात्तम्। इत्युक्ते वाक्यं किमर्थं गृहीतम्, अन्यथा सत्यम् इत्येतत् पदजन्यपदार्थोपस्थितिः इति वक्तुं शक्यते खलु। सत्यम् इत्येतत् पदं श्रुत्वा या पदार्थोपस्थितिर्जायते अस्माकं तद् ब्रह्मविषयिणी इति वक्तुं शक्यते। परन्तु किं भवति, पदं कदापि अखण्डाकारबोधं न जनयति। पदार्थोपस्थितिः
अखण्डाकारपदार्थोपस्थितिः इति नास्ति। लक्षणया वक्तुं शक्यते, तदर्थमपि पदान्तरसमभिव्याहारादिकम् अपेक्षते। तस्मात् वाक्यम् उपात्तम् अखण्डा नाम किमस्ति, अखण्डार्थवाक्यं भवेत्, तदा एव निर्विकल्पकशाब्दबोधः। एवञ्च निर्विकल्पकशाब्दबोधसिद्ध्यर्थं वाक्यस्य अपेक्षा अस्ति। तस्मात् तत्र सत्यं सर्वं वाच्यम् इति वाक्यं तत्र प्रयुक्तम् इति वक्तव्यं। वाक्यं तु लक्षणया निर्विकल्पकं ज्ञानं जनयिष्यति तात्पर्यानुसारेण। सर्वपदं किमर्थम् इति मया पूर्वमेव उक्तं। सर्वपदं सत्यत्वव्यापकत्वं विषयतायां प्रापयितुं, सत्यत्वव्यापिकाया विषयता। सत्यं सर्वं वाच्यं, सत्यत्वव्यापकविषयता अत्र तद्व्यक्तित्वेन ग्राह्या। सत्यत्वव्यापिकाया विषयता, यत्र यत्र सत्यत्वं तत्र तत्र विद्यमाना विषयता, तादृशविषयतावत् भेदः वक्तव्यः। अन्यथा किं भवति, सत्यत्वप्रकारक यत्किञ्चित् विषयता, सत्यत्वप्रकारकज्ञानीय यत्किञ्चित् विषयता घटे अस्ति, तादृशविषयतावान् घटः तद्भिन्नत्वं पटे सिद्धम् इति सिद्धसाधनं स्यात्। अतः सत्यत्वव्यापकविषयता इत्युक्ते सत्यत्वप्रकारक सत्यत्वव्यापकं, सत्यत्वं यत्र यत्र तत्र तत्र विद्यमाना ज्ञानविषयता इत्युक्ते परमतरीत्या वेदादिप्रपञ्चे सर्वत्र सा विषयता, व्यापकीभूता विषयता इत्युक्ते तत्र सर्वत्र विद्यमाना विषयता ग्राह्या। तादृशविषयतावत् सर्वम् असद्भिन्नं सर्वं लभ्यते, तद्भिन्नत्वं साध्यते। इदमेव सद्भिन्नत्वम्, इदमेव सद्भिन्नत्वम् इत्युच्यमाने दोषो नास्ति। अत्र विषयता इत्यनेन मुख्यविशेष्यता विषयता स्वीकर्तव्या। विषयता व्यक्तिश्च मुख्यविशेष्यतारूपा ग्राह्या। तदानीं शङ्का भवति, निर्विकल्पकज्ञानीयतुरीयविषयता खलु अत्र भवति। निर्विकल्पकज्ञानम् अद्वैतिनां रीत्या अत्र निर्विकल्पकज्ञानं स्वीकृत्य योजनीयमस्ति। निर्विकल्पकज्ञाने का नाम मुख्यविशेष्यता? किञ्चिन्निष्ठप्रकारता अनिरूपिता विशेष्यता। निर्विकल्पकज्ञानीय तुरीय निर्विकल्पकज्ञानीय विषयता विशेष्यता रूपा प्रकारता रूपा इत्यादिकं नास्ति, तुरीय विषयता स्वीक्रियते इति वक्तव्यम्। मुख्यविशेष्यता नाम का? प्रकारता अनवच्छिन्न विशेष्यता मुख्यविशेष्यता। प्रकारता अनवच्छिन्न विशेष्यता इत्युक्ते तत्र प्रकारता किञ्चित् अन्यनिरूपिता प्रकारता इत्यादिकं वक्तव्यं खलु, तत्सर्वं वक्तुं न शक्यते। तस्मात् निर्विकल्पकज्ञानीय विषयता तुरीय विषयता इति परमते वर्तते। इदानीं निर्विकल्पकज्ञानीय मुख्यविशेष्यता इत्युक्ते कोऽर्थः इति आयाति। तर्हि निर्विकल्पकज्ञानीय तुरीयविषयतायां मुख्यविशेष्यतात्वं कथम् इति शङ्कायां तत्र उच्यते। मुख्यविशेष्यतात्वञ्च प्रकारता सांसर्गिक प्रकारताख्यविषयता सांसर्गिकविषयता अन्यविषयतात्वम् इति विशेष्यतात्वम्। इदमेव प्रकारता सांसर्गिकविषयता अन्यविषयतात्वम्, अत्र विशेष्यतात्वम् इति। अत्र निर्विकल्पकज्ञानीयं चेत् पुनः मुख्यमेव तद्भवति। अतः मुख्यत्वम् इत्यस्य अंशस्य अन्यः इतोपि किञ्चित् परिष्कारः अपेक्षते इति भाति, तद् द्रष्टव्यम्। अस्तु, एवं रीत्या अत्र उक्तमस्ति। एतावदेव इदानीं विवक्षितम्। इदानीम् इतोपि कश्चित् अंशः अत्र वस्तुगत्या वक्तव्यः। मया सः विषयः आरभ्यते चेत् न समापयितुं शक्यते, अथापि किञ्चित् तत्र किमस्ति इति वदामि। प्रथममिथ्यात्वान्तर्गतः विचारः, महान् विचारः अयमेव। इतः परं यः अवशिष्टः इति मया उक्तं स एव विचारः प्रथममिथ्यात्वविचारस्य अर्धाधिकभागः अयमेव विचारः। ब्रह्मानन्दीये किं कृतं, प्रसङ्गात् एकः विचारः आरब्धः, गुणादिकं गुण्यादिना भिन्ना भिन्नं समानाधिकृतत्वात् इति एकं स्थलम् आनीतं खलु। इदं स्थलं किमर्थम् आनीतम् इत्युक्ते तदेव प्रसङ्गात् आनीतम्।
तत्र सद्भिन्नत्व असद्भिन्नत्व एतदुभयं साध्यते इत्युक्ते एकांशे अंशतः सिद्धसाधनम् इत्युक्तम्। पूर्वपक्षिणा एकः दोषः पृष्टः, सद्भिन्नत्व असद्भिन्नत्व एतदुभयं साध्यते। उभयं यदा साध्यते तर्हि प्रतिपक्षी एवं चिन्तयेत्, असद्भिन्नत्वं मम सिद्धम्, असद्भिन्नत्वं मम नूतनं नास्ति, तन्न साधनीयम्, सद्भिन्नत्वमेव नूतनम् अस्ति, तस्मात् एकांशः साध्यस्य एकांशः सिद्धः, तस्मात् अंशतः सिद्धसाधनम् इत्युक्तम्। तत्र खण्डनं कृतं सिद्धान्तिना, एवं न, यत्र मिलितप्रतीतिरुद्देश्य उभयत्वावच्छिन्नं यत्र साध्यं भवति तत्र एकांशः सिद्धः इति कृत्वा सिद्धसाधन उद्भावन सम्प्रदायः शास्त्रग्रन्थे नास्ति इत्युक्त्वा खण्डनं कृतम्। प्रकृते च सद्भिन्नत्व असद्भिन्नत्व उभयं साध्यम्। असद्भिन्नत्वं तव सिद्धं सत्यं, तथापि उभयत्वावच्छेदेन साध्यस्य पक्षे सिद्धिर्नास्ति इति कृत्वा, उभयत्वावच्छिन्नस्य सिद्धिर्नास्ति इति कृत्वा दोषो नास्ति इति प्रदर्श्य तत्र सम्मत्यर्थम् एकं स्थलम् उदाहृतं। मीमांसकैः भेदाभेदः यदा साध्यते, भेदाभेदसाधनाय नैयायिकान् प्रति क्रियमाणे प्रयोगे नैयायिकाः इमं प्रयोगं खण्डयन्ति, परन्तु अंशतः सिद्धसाधनमिति दोषं नोद्भावयन्ति इति तत्र कथकसम्प्रदायः प्रदर्शितः। गुणादिकं गुण्यादिना भिन्ना भिन्नं समानाधिकृतत्वात् इति प्रयोगः। अत्र गुणादिकम् इत्युक्ते गुणः इति पक्षः भवतु, गुणादिकमिति नापेक्षते, गुणः गुणः गुणिप्रतियोगिकभेदाभेदवत् भेदाभेदवान् इति प्रयोगः आयाति। गुणः गुणिप्रतियोगिकभेदाभेद उभयवान् इति प्रयोगः आयाति। मीमांसकः नैयायिकं प्रति प्रयुङ्क्ते, नैयायिकस्य तु गुणगुणिनोर्भेदः सिद्धः, अभेद एव नूतनः, परन्तु इदम् अनुमानं खण्डयन्तः नैयायिकाः मणिकारादयः अत्र अंशतः सिद्धसाधनमस्ति इति दोषं नोक्तवन्तः। अन्यं कञ्चन दोषम् उक्त्वा इदम् अनुमानं ते खण्डयन्ति, परन्तु अंशतः सिद्धसाधनमिति दोषं न वदन्ति इत्युक्त्वा, एवञ्च अत्रापि गुणः गुणिप्रतियोगिकभेदाभेद उभयवान् इति यदा उभयत्वेन साध्यं विवक्षितं, तत्र एकांशे सिद्धिमात्रेण सिद्धसाधनता नास्ति इति प्रदर्शनाय इदं स्थलम् उदाहृतं तावदेव। अत्र तु आचार्यः ब्रह्मानन्दस्वामी पादाः आचार्याः तत्र लब्धावसराः अत्र विशिष्य विचारं कुर्वन्ति, यतोहि भेदाभेदरूपं तादात्म्यं वेदान्तिमतेपि आवश्यकं खलु। तस्मात् इदम् अनुमानं सिद्धान्तिनामेव अपेक्षिते, सिद्धान्तिनामेव सम्मतमिदम् अनुमानं। वेदान्त सम्प्रदाये भेदाभेद सम्बन्धः तादात्म्यम् इत्युच्यते, भेदाभेदरूपं तादात्म्यम् इष्यते, तर्हि अस्माकमेव अयं प्रयोगः इति रीत्या अस्य प्रयोगस्य सार्थक्यं निरूपयन् भेदाभेदरूपं तादात्म्यं साधयति। तादात्म्यसम्बन्धः अस्माकं सर्वत्र अपेक्षते खलु, तर्हि अयमेव अवकाशः तस्य तादात्म्यसम्बन्धस्य नैयायिकान् खण्डयित्वा तादात्म्यसम्बन्धं निरूपयितुम् अयमेव अवकाशः इति मत्वा ब्रह्मानन्दस्वामिनः अत्र महता यत्नेन इदम् अनुमानमेव स्वीकृत्य तादात्म्यसम्बन्धं साधयन्ति। तदर्थम् अनेकाः कोटयः अत्र कृताः वर्तन्ते। तादात्म्यम् इति सम्बन्धः यद्यपि तत्र भामतीकारैरेव तादात्म्यसम्बन्धः स्वीकर्तव्यः इति कुत्र समन्वयाधिकरणे हाटककटक भामती इति कश्चन सन्दर्भः, तत्र कश्चन पराक्रमः कृतः, तैः भेदाभेदसम्बन्धः अवश्यं, कार्यकारणयोः उपादान उपादेयोः भेदाभेदः इति साधितम्। अनन्तरं तस्य पर्यवसानं कृतं अभेदोपादाना भेदकल्पना इति। मीमांसकानां भेदाभेदसम्बन्धापेक्षया अद्वैतिनां भेदाभेदसम्बन्धे कश्चित् विशेषः। मीमांसकैस्तु भेदः अभेदश्च समसत्ताकः इष्यते। यत्र भेदाभेदः वक्तव्यः
तत्र समसत्ताकभेदाभेदसम्बन्धः इष्यते। कुत्र अयं भेदाभेदः वक्तव्यः इत्युक्ते नैयायिकैः समवायस्थलम् उच्यते खलु। पञ्चस्थलानि भवन्ति, अयुतसिद्धयोः सम्बन्धः समवायः। तर्हि अयुतसिद्धानां मध्ये यः समवायसम्बन्धः उच्यते तत्र सर्वत्र तादात्म्यसम्बन्धः मीमांसकानां वेदान्तिनां च। यद्यपि तत्र पञ्चस्थलानि न भवन्ति यतः विशेषपदार्थः नाङ्गीक्रियते, अस्तु यद्भवति तत्। गुणगुणीभावः क्रियाक्रियावतोः एतादृशस्थले समवायसम्बन्धः इति नैयायिकाः वदन्ति। मीमांसकानां तार्किकाणां मीमांसकानां वेदान्तिनां च तत्र भेदाभेदसम्बन्धः, भेदाभेदरूपं तादात्म्यं। वस्तुगत्या तादात्म्यम् इति शब्देन व्यवहरन्ति। नैयायिकास्तु तादात्म्यम् इति शब्दः कुत्र वदन्ति इत्युक्ते केवल अभेदसम्बन्धः। नीलो घटः इत्यत्र नीलाभिन्नो घटः, नीलवदभिन्नो घटः इत्येवम् अभेदसम्बन्धेन अन्वयः इति उच्यते। सः अत्यन्ताभेदः। अत्यन्ताभेदः इत्यर्थे नैयायिकाः तादात्म्यम् इति वदन्ति। कार्यकारणभावादिकम् यदा उच्यते कपालं तादात्म्यसम्बन्धेन कपाले अस्ति एवं रीत्या व्यवहारं कुर्वन्ति। नैयायिकैः अत्यन्ताभेदः इत्यर्थे तादात्म्यम् इति शब्दः प्रयुज्यते। मीमांसकैः वेदान्तिभिश्च भेदाभेदः इत्यर्थे तादात्म्यशब्दः प्रयुज्यते। अयञ्च तादात्म्यसम्बन्धः, भेदाभेदरूपः तादात्म्यसम्बन्धः नैयायिकाभिमत सम्बन्धत्रितयस्थानीयः इति ज्ञातव्यम्। नैयायिकैः समवायसम्बन्धस्थलं यदुच्यते तत्रापि भेदाभेदः। नैयायिकैः अभेदसम्बन्धः इति यः उच्यते, अभेदसम्बन्धः इत्युच्यते तत्रापि भेदाभेदः। स्वरूपसम्बन्धस्थलम् इति यदुच्यते तत्रापि भेदाभेद एव इति सम्बन्धत्रयस्य प्रविलापनं क्रियते। लाघवेन सम्बन्धत्रयं परित्यज्य तस्मिन् स्थाने तादात्म्यसम्बन्धस्य अभिषेकः क्रियते। एवं वर्तते स्थितिः। अत एव अयं तादात्म्यसम्बन्धः वृत्तिनियामकः, कुत्रचित् वृत्ति अनियामकश्च। यथा संयोगः तार्किकैः उच्यमानः, कश्चित् संयोगः वृत्तिनियामकः, कश्चित् संयोगः वृत्ति अनियामकः वर्तते इति प्रतीति हेतुभूतः सम्बन्धः, प्रयोजकीभूतः संयोगस्तु वृत्तिनियामकः। एवञ्च तादात्म्यमपि कार्यकारणयोः उपादान उपादेयोर्यत् तादात्म्यं तत्र वर्तते इति प्रतीति नियामकम् इति मन्यते, तर्हि वृत्तिनियामकं। कुत्रचित् वृत्तिनियामकं न भवति, तत्सर्वं प्रतीत्यनुसारेण कल्पनीयम् इत्येव। एवञ्च तादात्म्यसम्बन्धस्य अस्मदभिमततादात्म्यसम्बन्धस्य वृत्तिनियामकत्वं वृत्ति अनियामकत्वं च स्थलभेदेन इष्यते इत्येतत् सर्वं मया तत्र अस्माभिः अवश्यं धर्तव्याः केचन विषयाः एवं उच्यन्ते तावदेव। अन्योपि विशेषः, मीमांसकैः भेदाभेदसम्बन्धः समसत्ताकभेदाभेदः, तत्र भेदः अभेदश्च समसत्ताकः स्वीकृतः। नैयायिकास्तत्र मुख्यं दूषणं किं वदन्ति, भेद अभेदयोः परस्परविरोधः, परस्परविरुद्धयोः कथम् एकत्र स्थितिः, समानाधिकरण्यं कथं, भेदोऽप्यस्ति अभेदोऽप्यस्ति इति कथं विरुद्धत्वादेव इत्येव खण्डयन्ति। मीमांसकानां तत्र प्रसिद्धं समाधानं, विरोध इति कुत्र वर्तते, यः प्रमाणं विना प्रतीयते तत् विरुद्धम् इति वक्तव्यम्। इदं तु प्रमाणेन प्रतीयते, तस्मात् तत्र विरोध एव न प्रष्टव्यः इति। यतोहि अत्यन्त ऐक्यं यत्र अस्ति तत्र समानाधिकरण्येन व्यवहारो नास्ति, घटकलशः इति नास्ति। अत्यन्तभेदः यत्र अस्ति तत्रापि समानाधिकरण्येन व्यवहारो नास्ति, घटः पटः इति नास्ति। एवञ्च यत्र समानाधिकरण्येन व्यवहारः तत्र अत्यन्तभेदोऽपि न, अत्यन्त अभेदोऽपि न। कुत्र तथा, नीलो घटः, रामो दाशरथिः, बहु वर्तते खलु एवं रीत्या। मृद्घटः एवं रीत्या यानि स्थलानि भवन्ति तत्र सर्वत्र समानाधिकरण्यव्यवहारः अस्ति। अयञ्च व्यवहारः इत्युक्ते एतादृशज्ञानविषयत्वं केवलं भेदस्य इत्यपि वक्तुं न शक्यते, केवलस्य अभेदस्य इत्यपि वक्तुं न शक्यते। तस्मात्
प्रमाणेन इयं प्रतीतिर्जायते इति कृत्वा एतत् प्रतीतेर्यो विषयः सः भेदः अभेदश्च उभयम् इत्युक्त्वा मीमांसकैः समाधानं दीयते। अत्र भामतीकाराणां तृप्तिर्नास्ति। ते वदन्ति सत्यं प्रतीतिरस्ति, प्रतीतिस्तु प्रतीतिरस्ति ते तावता तत्र विरोधो नास्ति इति न। यतोहि प्रतीतेर्विषयीभूतपदार्थस्य सत्ता का इति परीक्षणीयं। विरोधोऽपि परिहर्तुं शक्यते, प्रतीतिरपि योजयितुं शक्यते चेत् तत् खलु वरं। प्रतीतिरस्ति तस्मात् विरोधो न प्रष्टव्यः इति न। प्रतीतिस्तु भ्रान्त्यापि स्यात्, एवं खलु। तस्मात् प्रतीयमाने एव अस्माभिः बहुत्र विरोधः पृच्छ्यते। नीलं तमश्चलति इति प्रतीतिरस्ति इति उक्त्वा खलु प्रतीतिं वदन्ति परे। प्रतीतिरस्ति तथैव अस्तु इति नोच्यते, प्रतीति परीक्षणीया। तर्हि भेदाभेद उभयस्य भानम् अपेक्षते, तद् अङ्गीकरोमि, परन्तु उभयोः समसत्ताकत्वं मास्तु। एकस्य वास्तविकत्वम् अपरस्य काल्पनिकत्वम् इत्यस्तु इति भेद। तर्हि अभेदोपादाना भेदकल्पना इति भामतीकारैरुक्तम्। अत्र इदम् अवधेयम्, अभेदोपादाना भेदकल्पना इत्यत्र सर्वत्र अभेदः अधिकसत्ताकः भेदः न्यूनसत्ताकः इत्यपि न। उपादान उपादेय भवस्थले तथा, परिणाम्युपादान उपादेयोर्विषये तथा। तस्मिन् सन्दर्भे भामत्यां यत् सन्दर्भो विचारितः तस्मिन् सन्दर्भे हाटककटकयोः नाम सुवर्णकुण्डलयोः विषये विचारः आसीत्। तत् परिणाम्युपादानस्थलं, सुवर्णं कुण्डलस्य परिणाम्युपादानं। तर्हि सुवर्णकुण्डलयोः किं भेदो वा अभेदो वा इति विचारः प्रवृत्तः। तत्र अभेदः व्यावहारिकः, भेदः काल्पनिकः। अभेदः व्यावहारिकः, भेदः काल्पनिकः इत्यभिप्रेत्य अभेदोपादाना भेदकल्पना, अभेदः अधिकसत्ताकः भेदो न्यूनसत्ताकः इत्यभिप्रायेण तत्रत्य भामती ग्रन्थः। अन्यत्र तु कुत्रचित् अभेदस्य न्यूनसत्ता भेदस्य अधिकसत्ता इत्यपि भवति। तत्र यत् बाध्यते तद् तस्य न्यूनसत्ता वक्तव्या। इदं रजतम् इत्यस्ति, इदं पदार्थे रजततादात्म्यम् उत्पद्यते इति पठितम् अस्माभिः। इदं रजततादात्म्यं, तत्र भेदाभेदः, तादात्म्यम् उत्पद्यते नाम भेदाभेदः उत्पद्यते इत्यर्थः। तत्र अभेदो बाध्यते, भेदः व्यवस्थाप्यते। नेदं रजतम् इति बाधकज्ञानेन अभेदो बाध्यते। तर्हि तत्रत्य अभेदः प्रातिभासिकः, भेदो व्यावहारिकः इति ज्ञातव्यम्। एवञ्च सर्वत्र अभेदस्य अभेदः इति श्रुत्वा अद्वैतिनां झटिति आदरो भवति, अभेदस्यैव अधिकसत्ताकत्वम्। एवं न, एवं किमपि नास्ति, स्थलानुरोधेन वक्तव्यम् इति स्थितिरस्ति। एवञ्च द्वयोर्मध्ये एकस्य न्यूनसत्ता अपरस्य अधिकसत्ता, एवं सत्ताभेदं प्रकल्प्य विरोधपरिहारं कृत्वा एकज्ञानविषयत्वं वक्तुम् उचितम् इति भामतीकारैरुक्तम्। ब्रह्मानन्दस्वामिनस्तु किं वदन्ति, सत्ताभेदादिविचारे भेदादिविचारे एव मास्तु। ते प्रकारान्तरेण निरूपयन्ति। भेदाभेदसम्बन्धे घटकतया प्रविष्टः यः भेदः, कोऽयं भेदः कोऽयम् अभेदः इति महान् विचारस्तैः कृतः। किमिदं भेदत्वं किमिदम् अभेदत्वम् इति विचार्य तत्र भेदः इत्यनेन अन्योन्याभावः, अभेदः इत्यनेन भेदाभावः इति यदि विवक्षितं स्यात् तर्हि तयोः परस्परविरहरूपत्वेन विरोधो भवति। तदेव न वक्तुं शक्यम् इति महता यत्नेन विचार्य अत्र भेदत्वम् अभेदत्वं द्वयमपि अखण्डो धर्मः, अखण्डोपाधिः। भेदाभेदसम्बन्धः इत्यत्र सम्बन्धघटकतया भेदोऽपि प्रविष्टः अभेदोऽपि प्रविष्टः। तत्र भेदे भेदत्वमस्ति, अभेदे अभेदत्वमस्ति। संसर्गघटकतया प्रविष्टे भेदे भेदत्वम् अभेदत्वम् एतद्द्वयम् अखण्डम् इत्युक्त्वा तयोः विरोध एव नास्ति इत्येवं मीमांसकमतवदानीतं। परन्तु मीमांसकमतं न, मीमांसकैः अन्योन्याभावः एव स्वीकृतः, परन्तु अत्र अन्योन्याभावो न अयम् इति एतादृशनिरूपणम् अत्र विशिष्य ब्रह्मानन्दस्वामिभिः कृतमस्ति। मृद्घटः इत्यत्र भामतीकारैः एका कारिका उद्धृता। तस्याः कारिकायाः अर्थोऽपि विशिष्य परीक्षितः। कारणात्मना नानात्वं, कार्यात्मना तु नानात्वम् अभेदः कारणात्मना, हेमात्मना तथा भेदः कुण्डलाद्यात्मना भिदा इत्येका कारिका भामत्याम् उदाहृता।
अस्याः कारिकायाः यथाश्रुतार्थो न ग्राह्यः इति कश्चन विचारः कृतः। इत्युक्ते कारणात्मना ऐक्यं कार्यात्मना भेदः इत्युक्ते अन्येन रूपेण मृत्वेन रूपेण अभेदः घटत्वकलशत्वाभ्यां घटकलशः इत्यत्र घटत्वकलशत्वाभ्यां भेदः घटकलशयोः मृदात्मना अभेदः घटत्वकलशत्वाभ्यां भेदः एवं भेदाभेदौ इति प्रतीयते तथा न इत्युक्तम्। कारिकां श्रुत्वा तथैव प्रतीयते भामतीं पठित्वापि तथैव प्रतीयते परन्तु एवं न इत्युक्तम्। घट इत्युक्ते पश्यतु कलशः घटः कलशः घट इति मास्तु क्षम्यतां घटः शरावः वस्तुद्वयं वक्तव्यं मृन्निर्मितपदार्थद्वयं वक्तव्यं घटः शरावः घटशरावयोर्भेदः खलु अभेदोऽप्यस्ति मृत्वेन रूपेण अभेदः घटत्व शरावत्वाभ्यां भेदः तथा च घटशरावयोः अभेदोऽप्यस्ति भेदोऽप्यस्ति मृत्वेन रूपेण अभेदः घटत्व शरावत्वाभ्यां भेदः कुण्डल कटकयोः कुण्डलत्व कटकत्वाभ्यां भेदः सुवर्णत्वेन अभेदः अयमेव भेदाभेदः इति उक्तमिव भाति तथा न यतः यदि अयमेव भेदाभेदो विवक्षितः तर्हि नैयायिकाः सिद्धसाधनम् उक्त्वा त्यक्त्वा गच्छेयुः। यतः अत्र विरोधः एव नास्ति विरोधम् उक्त्वा नैयायिकाः खण्डयन्ति खलु भेदाभेदं नैयायिकाः भेदाभेदः न साधयितुं शक्यते विरोधात् इति खण्डयन्ति रूपान्तरेण अभेदः रूपान्तरेण भेदश्चेत् विरोधः एव नास्ति सिद्धसाधनम् इति नैयायिकाः वदेयुः तस्मात् एवं न इत्युक्त्वा तस्य अर्थविशेषो निरूपितः याभ्यां रूपाभ्यां भेदः ताभ्यां रूपाभ्यामेव अभेदः इत्येवं रूपेण कश्चन विचारः कृतः। एवम् अनेके विषयाः तत्र निरूपिताः भेदाभेदसम्बन्धस्य अत्यन्तं निष्कर्षः कृतः। एतदपेक्षया निष्कर्षः कुत्रापि ग्रन्थे नोपलभ्यते मीमांसकग्रन्थेपि नोपलभ्यते कुत्रापि नोपलभ्यते तस्य अनेकाः कोटिः परीक्ष्य तस्य निर्धारणं कृतं कोऽयं भेदाभेदसम्बन्धो नाम किमर्थं सः स्वीकर्तव्यः तदेव मया नोक्तम् इदानीम् अवकाशो नास्ति। यदा विशेषणविशेष्ययोः सम्बन्धः प्रतीयते तदा विशेषणभेदसमानाधिकरणे एव सः सम्बन्धः प्रतीयते इत्यादि युक्तिमुक्त्वा अत्र अनुमानेन भेदाभेदसम्बन्धं साधयितुं महान् विचारः प्रदर्शितः। अयं विषयः अन्यत्र न उपलभ्यते। अयमेव अत्र वस्तुगत्या प्रथममिथ्यात्वप्रकरणे ब्रह्मानन्दीये विद्यमानः विशेषः। तत् ब्रह्मानन्दीयमेव वस्तुगत्या पठनीयम् अन्यथा एतादृश उपन्यासमात्रेण न तस्य तत्त्वं न अवगन्तुं शक्यते। परन्तु एवं कश्चित् विषयः वर्तते इति छात्राः जानन्तु इति मत्वा उक्तम्। अद्य एतावता उपसंहारः क्रियते। श्वः प्रातःकाले कर्तव्यमस्ति 7:30 श्वः प्रातःकाले पाठः क्रियते। सायङ्काले अन्यत्र गन्तव्यम् अवकाशो नास्ति। अद्य उपसंहरामि। श्रीगुरुभ्यो नमः। ओम तत्सत्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते